श्री गुरुभ्यो नमः। हरि ओम। ओम नमो भगवते वासुदेवाय। ओम श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकं भगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे अन्तभाग्यं जनानाम् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति पतजनः श्रुत्रतैव स्फुटेयम् एते तावत् त्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुरधीशमेवाश्रयामः सत्त्वय्यत्तत्पराभ्यामपरिकलनतो निर्मलन्तेन तावद् भूतैर्बोधीन्द्रियैस्ते वपुरुति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद्यदच्चाधितपरसुखजित् गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे ग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलिसुभकदमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मानो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्याम् तेनैवोदेति लीला प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिम विभवा कुण्ठरूपम् तत्ते प्रत्यग्रधाराधर ललितकला यावलीकेलिकारम् लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्दसन्दो हमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवके दावः जीवभाजाम् इत्येवं पूर्वमालोचितमचितमया नैव मद्याभिजाने नो जे जीवाः कथौ वा मधुरतरमिदं त्वत्वपुश्चित्रशास्त्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरसुधाम्भोधिभूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्थान् कामानचस्रं वितरति परमानन्दसान्द्राङ्गतिं च इत्तन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं शूद्रन्तं चक्रवाटी ध्रुममभिलषति व्यक्तिमर्तिव्रजोऽयम् कारुण्यात् काममन्यन् तदति खलु परे स्वात्मदस्त्वौ विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वञ्चात्मा रामये वेद्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां
तेजः संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिल विदसि न क्वापि ते सङ्गवार्ता तत्त्वाताघारवासिन् मुरहर भगवच्छप्तमुख्याश्रयोऽसि इति श्रीमन्नारायणीये भगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् अथ श्रीमन्नारायणीयं द्वितीयं दशकं भगवत्स्वरूपवर्णनम् सूर्यस्पर्धिकिरीडमूर्ध्वतिलक प्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमात्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं गण्डोज्ज्वलकौस्तुभम् त्वद्रूपौ वनमाल्यहारपटल श्रीवत्सदीप्तं भजे केयूराङ्गदकङ्कणोत्तममः रत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतकदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधान् तोऽपि मधुरं माधुर्यधुर्यातपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वत्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तद्दातृं मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्यापदकष्टमच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयात चापलफला चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहृदय वेयं परेष्वस्तिरेत्यस्मिन्नन्यदभिप्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वद्ध्यानगुणानुकीर्तनरस सक्ता हि भक्ता जना तेष्वेषा वसति स्थिरैव तैद प्रस्तावदत्तादरा एवं भूतमनोज्ञता नवसुधान्निष्यन्दसन्दोहनम् त्वद्रूपौ परचिद्रसायनमयं चेतोकरं शृण्वताम् सत्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यभिषीतबाष्पविसरै आनन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगत्वयात् कर्म ज्ञानमयादृशोत्तमतरो योगीश्वरै गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषै लभ्या रमावल्लभ निष्कामन्नियतः स्वधर्मचरणं यत्कर्म योगाभिदं तद्धूरेत्यफलै यदौपनिषदः ज्ञानोपलभ्यं पुनः तत्त्वो व्यक्ततया सुदुर्गमदरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान् याचर्य निर्यन्मला बोधे भक्तिपदे तवाप्युचितता मायान्ति किं तावता पृष्ट्वा तर्कपथे परन्तव वपुर्
ब्रह्माख्यमन्ये पुनः चित्तात्र त्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतचरी निर्मजज्ञेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवी मक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पदः प्रेम गौढिरसाद्रता धृततरम् वातालयाधीश्वरः इति श्रीमन्नारायणीयं भगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तम्। अथ श्रीमन्नारायणीयं भक्तस्वरूपवर्णनं द्वितीयं दशकं पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणगताः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममुनहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् कदक्लिष्टं कष्टं तव चरणसेवारसभरे प्यानासक्तं चित्तं भवति पदविष्णु कुरु दयाम् भवत्पादाम्भोजस्मरणरसिको नाम निवहानहङ्गायं गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्धनुकृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन् निशमयि शोकभिरहिताः भवद्भक्ता मुक्ताः सुखगति मसक्ता विदधते मुनिप्रौढारूढा जगति खलु कूढात्मकदयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः सरन्तीशस्वैरं सततपरिनिर्भातपरचित् सदानन्दाद्वैतप्रसरपरिमग्नाः किमपरं भवद्भक्तिस्पीता भवतु मम सैव प्रशमये अशेषक्लेशौगन्न खलु हृदि सन्देहकनिकां न चेद्व्यासस्योक्तिस्तव च वचनन्नैगमवचः भवेन्मिथ्यारत्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिल परितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दा त्वयि दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान्मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमपि च ते भूचनविधौ भवन्मूर्त्यालोके नयनमतते पादतुलसी भरित्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूता दिव्यादि प्रसभफलिचलिते मामग्रहृदि त्वदीयं दत्रूपम् परमसुखचिद्रूपमुदीयात् उदञ्चत्रोमाञ्चो कलित बहुहर्षाश्रुनिवहः यथा विस्मर्यासं धुरुपशम पीठा परिभवान् मरुद्देहादीशत् त्वयि खलु परं चोपि सुखिनः भवत्स्नेही सोऽहं सुबहुपरितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरद कदभारं प्रशमयन् भवद्भक्तोऽधंसं झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदिया अहं तावत् देव प्रहित विविधार्थ प्रलपितः
पुलः पुरः क्लिप्ते पादे भरत तव नेष्यामि दिवसान् यदा शक्तिव्यक्तं नतिनुनितिशेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं नाम भक्तिप्रार्थनं चेति तृतीयं दशकं समाप्तम्। अथ श्रीमन्नारायणीयं चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढधा ताधिभिर्यमै आप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषय तथा हृहृत्यास्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतः धारयेम दिशनां मुहुर्मुहुः तेन भक्तिरसमन्तराद्रदाम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वत्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन् मधुरता हृदात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि देव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रितः पुनरतः परिच्युदाव आरभेमहि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लस त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्षरसिकक्रमेण वा मोघवश्यमनिलं षडाश्रयै गृह्णयद्यजसुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन् नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतु मूर्धतः सार्धमेव करनैर्निरीयते अग्निवासरवलक्षभक्षगै रुत्तरायनजुषा च दैवतैः प्रापितोरविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्तितोत्तमहरालये यदा शेषवक्त्रदहनोन्मरनोष्मनार्थ्यते ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदे तवा वसन् प्राकृतप्रलय एति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविभित्य जगदण्डमोजसा तस्य चक्षति पयो महो निलत्यो महत् प्रकृतिसप्तकावृतीः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिघतिमीदृशी व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदया उच्चरन् मणिलिलेश पाहि माम् इति श्रीमन्नारायणीयम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तम् अथ श्रीमन्नारायणीयं पञ्चमं दशकं विराट्पुरुषोत्पत्तिवर्णनं
व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक् प्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायाल्लयम् नो मृत्युश्च तदामृतं च समभून् नान्हो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यताः किल परानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवः विश्वं च कार्यौ विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषान्नैव वदन्त्यसत्त्वमयि भोस् सत्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणि त्वयि चुक्षुभे त्रिभुवनि भावाय माया स्वयं मायातः खलु कालशक्तिरखिल दृष्टन् स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालातिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वन्महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णु भवत्प्रेरणा सोऽहं च त्रिगुणात्क्रमात् त्रिविधता मासाद्य वैकारिकः भूयस्तैजसतामसा विधि भवन् नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाच्यश्विनः वह्नीन्द्राच्युतमित्रकान् भिधुविधि श्रीरुद्रशारीरकान् भूमन्मानसभूत्यहङ्कृतिमिल चित्ताख्यवृत्त्यन्वितं तच्चान्दः करणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामशांशात् पुनः तन्मान्त्रन्नभसो मरुत्पुरपति शब्दो जनित्वत्फलात् शब्दात् व्योमततः ससर्जित विभो स्पर्शन्ततो मारुतं तस्माद्रूपमतो महोतचरसं तोयं च गन्धं महीम् एवं माधव पूर्वकलना तात्यात्यधर्मान्वितं भूतग्राममिवं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः कृदक् नो शेखुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविदसूक्तिभिर्नुतगुणस्तत्त्वान्यमून्याविशञ्चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डव्यधाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समा निर्बिन्धन्न कृदाश्चतुर्दश जगद्रूपौ विराटाह्वयम् साहस्रैः करपादमूर्धनिवहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमान्त्राय स्वसर्वामयात्
इति श्रीमन्नारायणीये विराट् पुरुषोपत्तिवर्णनं नाम पञ्चमं दशकं समाप्तम्। अथ श्रीमन्नारायणीयं षष्ठं दशकं विराट्देहस्य जगदात्मात्मवर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वतन्ति पादोर्ध्वदेशमपि देवरसातलन्ते पुल्बत्वयं खलु महातल मद्बुधात्मन् जङ्घे तलातलमतोऽसु तलं च जानु किञ्चोरुभागयुगलौ वितलातले त्वे क्षोणीतलं जगनमम्बरमङ्कनाभिः वक्षंश्च चक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यै निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्दच्छन्दांसि केशवगण तव केशपाशाः उल्लासि चिल्लियुगलं द्रिहिणस्य गेकं पक्ष्मानि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन् नधरोत्तरोष्टौ तारागणश्च दशनश्च मनश्च दंष्ट्रा मायाविलासहसितं स्वसितं समीरः जिह्वाजलौ वचनमीशशकुन्तपङ्क्तिः सिद्धादयः स्वरगण मुखरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवक पृष्टं त्वधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवह वसनन्तु सन्ध्ये शेपः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते अस्त्युष्ट्रसैन्धवमुख गमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहुकुचारूरु युग्मचरणं करुण उदेते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाट्यः सरित्समुगयस्तरवश्चरोम जीयादिदौ वपुरनिर्वचनीयमीश ईदृग्जगन्मयवपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट्देहस्य जगदात्मात्मवर्णनं नाम षष्ठं दशकम् अथ श्रीमन्नारायणीयं सप्तमं दशकम् हिरण्यगर्भोपतिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मकजगत् रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकारविकसन् नानासि सृक्षारसः सोऽयौ विश्वविसर्गतप्तहृदयः सम्पद्य मानस्वयं बोधं कल्वनवाप्य विश्वविषयं चित्ताकुलस्तस्थिवान् तावत्त्वं जगतां पतेतपतपेत्येवं हि वैहायसी वाणी मे नमशिश्रवः श्रुतिसुखां कुर्वंस्तपः प्रेरणाम् ओसौ मामवदत् पुमानिति जल पूर्णे जगन्मण्डले
दिक्षुद्वीक्ष्य किमप्यदीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमात्त तपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेघाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुख भावास्तु दूरं गताः सान्द्रानन्दजरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभाविधौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिष्यामाव दादत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जना तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजशौरभैककुतुका लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनात्यासिदं भास्वत्कोटिलसत्किरीटखड्गात् या कल्पति प्राकृती श्रीवत्साङ्कितमातकौस्तुभमणि छायारूढं कारणं विश्वेषां तव रूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशम् आवृण्वानमुदारमन्दहसित सन्ध्यप्रसानाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुष्टुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपातोरुहे हर्षावेशवशौ वधोनिपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञान तदा पादयत्वैदात्वैदभवत्स्वरूपपर मिथ्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमततं हस्तेन हस्ते स्पृशन् ओधस्ते भविता न सर्गभिधिभिर्बन्धोऽपि सञ्जायते इत्याभाक्ष्य चिरं प्रदोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन् नुल्लासयोल्लाघताम् इति श्रीमन्नारायणीये हिरण्यगर्भोपतिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् अथ श्रीमन्नारायणीयम् अष्टमं दशकम् प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनिर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समन्स्वरुष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टं करोत्यनुदिनं स भवत्प्रसादात्
प्राब्रह्म कल्पजनुषां च परायुषान्तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशतप्तमधुना स्ववयोर्धरूपम् एकं परार्थमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिना पतरणे च भवद्विलासान् दिनावसात्तेन सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति तच्छटरं समीयुः तदेतमेकार्णवमास विश्वं तवैव वेशे फनिराजिशेषे जलैकशेषे भुवने स्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेद्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्र किल जीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिप्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विभुत्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेष्वसूक्ष्मात्मतया निचान्तस्थितेषु विश्वेषु तदाथ दृष्टिं ततस्त्वदीयादयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानं तदेतदम्भोरुहकुड्मलन्ते फले परात्तोयपथे प्ररूढं बहिर्निरीतं परिदस्फुरद्भिः स्वधामिभिर्ध्वान्तमलन्यकृन्तत् सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्म विधिराविरासीत् स्वयं प्रभुत्ताखिलवेद राशिषि अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामबरोगराशिं निरन्दिवाता लयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तम्। अथ श्रीमन्नारायणीयं नवमं दशकं जगत्सृष्टिवर्णनं स्थितत्सकमलोद्भवस्तव हिनाभिपङ्केरुके कुतस्त्विदितमम्बुधावुदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रदिदिशौ विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्याम्भुजां महार्णवविघूर्णितं कमलमेव तत् केवलं विलोक्य तदुपाश्रयन्तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सया निस्सहायो ह्यहं कुतस्त्विदिदमम्बुजं समजनीति चिन्तामगात् अमुक्ष्य हि सरोरुहः किमपि कारणं सम्भवे इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रठौधीः त्वदीयमतिमोहनं न तु कलेपरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिशन्न एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोध विशुद्धीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव किरूपमन्दतृषान् व्यचष्ट परितुष्टधीर्भुजगभोगमा
भागाश्रयं किरीटमकुटोल्लसत्कटकहारकेयूरयुं मणिस्फुरितमेकलं सुपरिवीतपीताम्बरं कलाकुसुमप्रभं कलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितं श्रुतिप्रकरदर्शितप्रचुरवैभवः श्रीपते हरे जय जय प्रभो पदमुपैषिदिष्ट्यादृशोः कुरुष्वदियमाशु मे भुवननिर्मितौ कर्मटा इति त्रिनिवर्णित वै स्वगुणबंहिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षतां गृहानमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वकिल साधनी मयि च भक्तिरत्युत्कटे युदूर्य किरमा दधामुदितचेतसौ वेधसं शतं कृततपस्ततस्त खलु दिव्य संवत्सरा अवाप्य च तपोफलं मतिफलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवत्फल विजृम्भितः पवनपाथसीपीतवान् तवैव कृपया पुनस्सरति जेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रभवृते प्रजानिर्मितौ तथाविध कृपाभरो गुरु मरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम्। अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्तितपलोध भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्तास्नूनि भूरुहमयानि तथा तिरश्चां चातिं मनुष्यनिवह नपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधान् स सृष्ट्वा उद्दामतामसपदार्थविधानदूनक तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहूर्णवाणी तावत् प्रकोपमुदितं प्रकृतिन्दितोऽस्य भ्रूमत्यजो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चि यादौ किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रनुन्नः प्राह प्रजा विरचनाय च सादरन्तं रुद्राभिसृष्टभयताकृति रुद्रसङ्गः सम्पूर्यमान भुवनत्रयभीतचेताः मामाप्रचासृच तपश्चरमङ्गलायेत् याचष्टतं कमलभूर्भवधीरितात्मा तस्यादसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्माधिकानभिसृजन्नत कर्तमञ्च वाणी विधाय विधिरङ्गज सङ्गुलोऽभूत् त्वद्बोधितैः सनगदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननकनाच्चतुरानन् नोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृत्तिम्
अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ चेत् देहमजो विभज्य स्त्रीपुंसभावमभजन् मनुनुद्वधूभ्यां धाप्यां च मानुषकुलानि विवर्धयं स्वं गोविन्दमारुत पुरेश निरुन्दिलो रोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्य वर्णनं नाम दशमं दशकं समाप्तम्। अथ श्रीमन्नारायणीयम् एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जयविजयशापवर्णनं हिरण्यकशिपो हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रभेदिरे मारुतमन्दिरेश मनोज्ञनैरेयशकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनौ विविक्षून् ध्वास्तौ जयस्तान् विजयोऽप्यरुन्धां तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रसेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवताश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवान्नवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्द यंस्तान्नभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ सम्भ्रमयोगेन भवैस्त्रिभिर्म उपेदमित्यान्तकृपन्यगाधीः त्वदीयभृत्यावत काश्यपातौ सुरारिवीरावुदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवाद्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषाण्यरुन्धां निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियांक्ष्मां सलिले निमज्य चचार गर्वात् विनदङ्गतावान् ततो जले सा सदृशं भवन्तं निशम्य बभ्राम गवेशयं स्वां भक्तैकदृश्य सकृपानिधे त्वं निरुन्दिरोगान् मरुतालयेत इति श्रीमन्नारायणीयं सनकादीनां वैकुण्ठप्रवेशवर्णनं जयविजयशापवर्णनं हिरण्यकशिपो हिरण्याक्षोपत्तिवर्णनं चेति एकादशं दशकं समाप्तम्। अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरवर्णनं च स्वायम्भुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रचासृजति मय्यव निर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जपि महीकिमहं करोमि इत्तन्त्वतङ्घ्रियुगलं चरणैयसोऽस्य नासापुटात् समभवत् शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात्
भूयोत कुम्भिसदृशः समजृम्भतास्त्वम् अभ्रे तथाभिदमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरगात् सहसूनुभिस्वैः कोसावचिन्त्य महिमा किटिरुन्थितो मे नासापुटात् किमु भवेदचितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनः परिणत्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवामुखघोरघोनः तूर्णप्रदीर्णजलतः परिघूर्णदक्ष्णा स्तोत्रून्मुनीन् शिशिरयन्नवतेरितत्त्वम् अन्तर्जलन्तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवे नरसातलस्तान् आकम्पयन् वसुमतीमगवेगयस्त्वम् दृष्ट्वा तदैत्यहतके नरसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातुकानविगणय्य सुरारिखेटान् दंष्ट्र पुरेण वसुधामदधा सलीलम् अभ्युत्तरन्न तदरान् दशनाक्रलग्न पुस्ताङ्कुराङ्गित इवाधिकपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्जन् ग्रीढावराह वपुरीश्वर पाहि लोकात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युत्तरवर्णनं चेति द्वादशं दशकं समाप्तम् इति श्रीमन्नारायणीये त्रयोदशं दशकं हिरण्याक्षवदवर्णनं हिरण्याक्षं तावत् वरद भवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारतमुनिः शनैरुचे नन्दन् तनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिकथितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति असन्तं बहुधरैः सुरुक्तैर्विध्यन्तं दितिसुदमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोदावादाय प्रसभमुदयुङ्क्ता मृदविधौ कदापानौ दैत्ये त्वमहि गृहिणोन्नगतः नियुद्धेन ग्रीटन् घटघटरवो घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे धृतममो निरन्द्या सन्ध्यादप्रथममिति धात्रा जगदिशे कदोन्मर्दे तस्मिंस्तव खलु कदा यादिति भुवः कदाघादात् भूमौ जडिति पतितायामहभोः ऋतुस्मेरास्यस्त्वन्तनुचकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि तदा नोरुरुचिषे ततः शूलङ्कालप्रतिमर्षि दैत्ये विसृजति त्वयि चिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदितुं स्वां समतनोत् कलन्माये माया स्वयि किल जहन्मोहनकरी भवच्चक्रत्योदिष्कनलवनिपातेन विदुते ततो माया चक्रे विदधघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम्
स्वपान्तागुप्तेन श्रवणपदमूले निरवधिः महाकायस्तोऽयं तव चरणपादप्रमथितः खलत्रक्तो वक्त्रा अपतदऋषिभिक्श्लाघितहतिः तथा त्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नन्दवरतनुम् त्वचिच्छन्दो रोमस्वपि कुशकनश्चक्षुषि घृतं चतुर्होदारोङ्घ्रौ श्रुकपिवदने चोदरयिडा गृहाजिह्वायान्ते परपुरुषकर्णे च समसाः विभो सौम्यो वीर्यौ वरदकळदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवदवर्णनं नाम त्रयोदशं दशकं समाप्तम्। अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानं समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुकन्निनाय समये खलु तत्र कद्दमाख्यः द्रुहिणिच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलि सरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुरा विष्कुरुषे स्म कर्दमायः सुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्ननुगृह्य निर्गतो भूः समनुष्यतरूपयामशिष्या गुणवत्या सुतया च देवहूत्या भवतीरितनारदोपदिष्टः समगा कर्दममाकति प्रदीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूक्षणया तदौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् धैता कामकृते कृते विमाने वनिताकुलसङ्कुलोन्नवात्मा व्यहरद्देवपथेषु देवहूत्या शतवर्षमतव्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनया समुद्यतोऽपि कान्ता पितकृत्वज्जननोत्सुकोऽन्यवासीत् निजभर्तृगिरा भवन्निषेवा निरतायामत देवहूद्यां कपिलस्त्वमजायता जनानां प्रतयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम्। अथ श्रीमन्नारायणीये पञ्चदशं दशकं कपिलोपदेशः। मतिरिह गुणसत्ता बन्धकृत्तेष्वसत्ता त्वमृतकृतपरुन्धे भक्तियोगस्तु शक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरुचित्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान् यपि हृदभिदं साक्षीः पुरुषः पञ्चविंशः इति विधितविभागो मुच्यते सौ प्रकृत्या
कपिलतनुरुचित्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणैर्गैर्नाच्यते पूरुषोऽयं यदि तु समचितस्यान् तत्पुनास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरितित्वं देवहूत्यै न्यगादीः विमलमतिरुपातैः दासनाद्यै मदङ्गम् गरुडसमधिरूढं दिव्यभूषायुधाङ्गम् रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरितित्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्दनैः कीर्तनाद्यैः मयि सुरसरिदोगप्रत्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्युयो विचेत्री कपिलतनुरितित्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बम् प्रतिति नमनुपुष्णन् स्त्रीचितो बाललाली विशतिः गृहसक्तो यातता मय्यभक्तः कपिलतनुरितित्वं देवहूत्यै न्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवघटितबोधः पीडयोत्सङ्ख्यबाल्यम् पुनरपि पदमुह्यत्येव तारुण्यकाले कपिलतनुरितित्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाधोपगामी मयि निहितमकामं कर्म तूदत्पदार्थं कपिलतनुरितित्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं कदो योगिसङ्गैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्याम् परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे पवनपुरेश त्वय्युपादत्स्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशः देशः पञ्चदशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।